हरि ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी नंदी गुरु गुरुद्रग गंगा प्रवासे पुष्करणे एतानि पुण्यतीर्थानि पितृतर्पण काले भवन्तु विष्णोर्विष्णोर्विष्णुः अद्य पुण्यानि ज्येष्ठे शुक्ले च सप्तम्या मूतर फाल्गुनी सिंहंगे श्रीचंद्रमासी चार्केद्य ब्रोसे स्थिते ग्रहादिषु मंगलोर हरिद्वारे मातामह्याश्च मे शुभे गुरुवासर पुण्यचो सारण्याश्च तिथुमय गौतम गोत्र कैलास सुलोचनात्मसुखिना दुर्गा प्रसादमिश्रेण क्रियते पितृतर्पणम्। भरद्वाजीय गोत्रस्य श्रीगणेशमतिसुता भरत कृष्ण भीमा अर्जुनमधुलोचनादयः सूना पद्मा च कुन्त्या चोषा वासन्ति च चञ्चला ऋषिकेश सुरमा च रजनीकान्तसहितं सर्वे पितृपुरुषार्मे मातृकुलस्य सर्वथा वैकुण्ठवासिनो सन्तु सप्तपुरुषपर्यन्तं राधा वैदेयपि सन्तु वनमुक्तान् सदा सता जगन्नाथय सरस्वत्या वृन्दा शान्तिलतां सजा प्रफुल्लचित्तपूर्णसा गायत्र्या च प्रदीपक प्रसन्नेन च सौभाग्या शोकज्योत्यात्मजाश्चिरा प्रशान्तरञ्जिताभ्यं च रमाकान्तेन संयुजा पद्मचरणमीनत्या रविशङ्करवेदवत्या पुरुषोत्तममधुभ्यं च जाताश्च कलिका पुनः प्राप्नुवन्तु सुसौख्यं च ऋषिरमांसजास्तथा पतञ्जलिकविप्रीत्या प्रतापेन विलासिता चित्तरञ्जनमीरभ्यां विभुनन्दनसुखदा सर्वे सन्तु सदैव धरत्र्यंश्चिरजीविना धनधान्यसुखसौख्यं समस्तु तेषां च जीवने। सर्वेषां मङ्गलम् अस्तु। ये जीविता सन्ति ते आजीवनं सदा धन जन गोपलक्ष्म्या परिपूर्णाः सन्तु। ये मृताः ते वैकुण्ठ प्रापकाः भवन्तु इति मम भगवत सप्तमुख्य श्रीलक्ष्मीनृसिंहचरणेषु मम विनीत अनुरोधः प्रार्थनास्ति। ओम नमो नर्मदबुद्धीश्वराय नमो नमः। ओम गंगे च यमुने च गोदावरी सरस्वती नर्मदे सिंधु कावेरी नंदी गुरु गुरुगोत्र गंगा प्रवास पुष्करण एतानि पुण्यतीर्थानि तर्पणकाले भवन्तु। ओम गौतम गोत्र अस्मत् पिता कैलासचन्द्र जलं स्वदा। गौतम गोत्र अस्मत् पिता कैलासचन्द्र जलं स्वदा। गौतम गोत्र अस्मत् पिता कैलासचन्द्र जलं स्वदा। गौतम गोत्र अस्मत् पितामह श्रीकर जलं स्वदा। गौतम गोत्र अस्मत् पितामह श्रीकर जलं स्वदा। गौतम गोत्र अस्मत् पितामह श्रीकर जलं स्वदा। गौतमपुत्र अस्मत् प्रपितामह जय करसमं जलं सुधा गौतमपुत्र अस्मत् प्रपितामह जय करसमं जलं सुधा गौतमपुत्र अस्मत् प्रपितामह जय कर जलं सुधा गौतमपुत्र अस्मत् पितामही महालक्ष्मी जलं सुधा गौतमपुत्र अस्मत् पितामही महालक्ष्मी जलं सुधा गौतमपुत्र अस्मत् पितामही महालक्ष्मी जलं सुधा गौतमपुत्र प्रपितामही सरस्वती जलं सुधा गौतमपुत्र अस्मत् प्रपितामही सरस्वती जलं सुधा गौतमपुत्र अस्मत् प्रपितामही सरस्वती देवी जलं सुधा। ओम भरद्वाज गोत्र अस्मत् मातामह भरत करसमं जलं स्वदा गौतमपुत्र भरद्वाज अस्मत् मातामह भरत करसमं सुधा भरद्वाज गोत्र अस्मत् मातामह भरत करसमं जलं सुधा गौतमपुत्र अस्मत् प्रमातामह भजन सुधा भरद्वाज प्रमातामह भजन सुधा व्रजपुत्र प्रमातामह भजन सुधा व्रजपुत्र प्रमातामह वनमालिकरजनं सुधा व्रजपुत्र प्रमातामह वनमालिकरजनं सुधा व्रजपुत्र प्रमातामह वनमालिकरजनं सुधा भरद्वाज प्रमातामह वनमाली देवसमजलं सुधा भरद्वाज अस्मत् मातामही सुनादेवी जलं सुधा भरद्वाज अस्मत् मातामही सुनादेवी जलं सुधा भरद्वाज मातामही सुनादेवी जलं जलं सुधा भरद्वाज अस्मत् प्रमातामही सुवर्णदेवी जलं सुधा भरद्वाज अस्मत् प्रमातामही सुवर्णदेवी जलं भरद्वाज प्रमातामही सुवर्णदेवी भरद्वाज वृद्ध प्रमातामही मुक्तादेवी जलं सुधा भरद्वाज वृद्ध प्रमातामही मुक्तादेवी जलं सुधा भरद्वाज अस्मत् कनिष्ठ मातामह श्रीकृष्ण चंद्र देवसमजलं सुधा। ओम भरद्वाज अस्मत् कनिष्ठ मातामह भीमसेन देवसमजलं सुधा भरद्वाज कनिष्ठ मातामह अर्जुन देवसमजलं सुधा भरद्वाज अस्मत् कनिष्ठ मातामह मधुसूदन जलं सुधा भरद्वाज कनिष्ठ मातामह त्रिलोचन देवसमजलं सुधा भरद्वाज अस्मत् कनिष्ठ मातामह मातामही भरद्वाज कनिष्ठ मातामही पद्मावती जलं सुधा भरद्वाज कनिष्ठ मातामही कुंती देवी जलं जलं सुधा भरद्वाज कनिष्ठ मातामही उषा देवी उषा राणी जलं सुधा भरद्वाज अस्मत् कनिष्ठ मातामही वासंती देवी जलं सुधा भरद्वाज कनिष्ठ मातामही चंद्रा देवी जलं सुधा। ओम भरद्वाज अस्मत् मातृकुलस्य सप्तपुरुषान् यावत् ये पितृपुरुषाः सन्ति तेभ्यः जलं स्वदा भरद्वाज अस्मात् मातृकुलस्य सप्तपुरुषान् यावत् ये पितृपुरुषाः सन्ति तेभ्यः जलं स्वदा भरद्वाज अस्मात् मातृकुलस्य सप्तपुरुषान् यावत् ये पितृपुरुषाः सन्ति तेभ्यः जलं स्वदा। सर्वेभ्यः पितृपुरुषेभ्यो नमो नमः। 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 सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् श्रीलक्ष्मीर्पणमस्तु। सर्वेषां मङ्गलं भवतु, सर्वेषां मङ्गलं भवतु। ॐ। सर्वेषां।